श्री गुरुभ्यो नमः हरिः ओम। श्रीमद् भागवतम कैंटो 5 द क्रिएटिव इंपेटस चैप्टर 5 लॉर्ड ऋषभदेवास टीचिंग्स टू हिज सन्स। ऋषभ उवाच नायं देहो देह बाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्त्वं शुद्येद्यस्माद् ब्रह्म सौख्यं त्वनन्तम् महत्सेवां द्वारं आहुर्विमुक्तेस्तमोद्वारं योषितां संगी संघं महान्तस्ते समचित्ता प्रशांता विमन्यवः सुहृदसादवो ये वा मयीषे कृतसौहृदार्ता जनेषु देहम्बरवार्तिकेषु गृहेषु जायात्मजरातिमत्सु न प्रीतियुक्ता यावदर्थाश्च लोके नूनं प्रमत्त कुरुते विकर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यत आत्मनोऽयम् असन् अपि क्लेशद आसदेहः पराभवस्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वम् यावत्क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनःकर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावत् यदा न पश्यत्ययता गुणेहां स्वार्थे प्रमत्त सहसा विपश्चेत् घतस्मृतिर्विन्दति तत्र तापान् आसाद्यमैथुन्यमघारमज्ञः पुंसस्त्रियामिथुनीभावमेतम् तयोर्मितो हृदयग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैर्जनस्य मोहोऽयम् अहं ममेति यदा मनोहृदयग्रन्थिरस्य कर्मानुबद्धो दृढ आश्लतेत तदा जनः सम्परिवर्तते स्मात् मुक्तपरं याद्यतिहाय हेतुम् हंसे गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या मत्कर्मभिर्मत्कथया च नित्यम् मद्देवसङ्गाद्गुणकीर्तनान्मे निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्मा विजयेन सद्रियक्
सच्छ्रद्धया ब्रह्मचर्येण शश्वत् असंप्रमादेन यमेन वाचाम् सर्वत्र मद्भाव विचक्षणेन ज्ञानेन विज्ञान विराजितेन योगेन द्रुत्युद्यम सत्वयुक्तो लिंगं व्यापोहेत् कुशलोहमाक्यम् कर्माशयं हृदय ग्रंथि बंधम् अविद्यया साधितं अप्रमत्तः अनेन योगेन यतोपदेशम् सम्यग् व्यापोह्यो परमेत योगात् पुत्रांश्च शिष्यांश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्तं विमन्युरनुशिष्याद् अथ ज्ञान् न योजयेत् कर्मसु कर्म मूढान् खं योजयन्मनुजोर्थं लभेत निपातयन्नष्टदृशं हि गर्ते लोकस्वयं श्रेयसि नष्टदृष्टिर् योर्तान् समीहेत निकामकामः अन्योन्यवैरसुकलेशहेतोरनन्तदुःखं च न वेदमूढः कस्तं स्वयं तत् अभिज्ञो विपश्चेद् अविद्यायाम् अन्तरे वर्तमानम् दृष्ट्वा पुनस्तं सगृणक्कु बुद्धिं प्रयोजयेत् उत्पतघं यतान्तम् गुरुर्न सस्यात् स्वजनो न सस्यात् पिता न स्याज्जननी न सा स्यात् दैवं न तत्स्यान्न पतिश्च सस्यान् न मोचयेद्यः समुपेत मृत्युम् इदं शरीरं मम दुर्विभाव्यम् सत्त्वं हि मे हृदयमित्र धर्मः पृष्टे कृतो मे यदधर्म आराध अतो हि मां वृषभं प्राहुरार्याः तस्माद् भवन्तो हृदयेन जाताः सर्वे महीयांसम् अमुं सनाभम् अक्लिष्टबुद्ध्या भरतं भजत्वम् शुश्रूषणं तद्भरणं प्रजानाम् भूतेषु वीरुद्य उदुत्तमाये सरीसृपास्तेषु सबोधनिष्ठाः ततो मनुष्या प्रमतास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये देवासुरेभ्यो मगवत्प्रदाना दक्षादयो ब्रह्मसुतास्तु तेषाम् भवपरस्सोत विरिञ्च वीर्यः समत्परोऽहं द्विजदेव देवः न ब्राह्मणैस्तुलये भूतमन्यत् पश्यामि विप्रा किमतः परं तु यस्मिन्नृभिः प्रहुतं श्रद्धयाहम् अश्नामि कामं न तथाग्निहोत्रे द्रुता तनोर्उशति मे पुराणी येनेह सत्त्वं परमं पवित्रम् शमोदमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चेत् येषां किमु स्याद् इतरेण तेषाम् अकिञ्चनानां मयि भक्तिबाजाम्
सर्वाणि मद्यिष्ण्यतया भवद्भिः चराणि भूतानि सुता ध्रुवाणि संभावितव्यानि पदे पदे वो विविक्तदृग्भिस्तदुहार्हणं मे मनोवचोद्रुक्करणे हितस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान् येन महाविमोहात् कृतान्तपाशान्न विमोक्तुमीशेत्। श्रीशुक उवाच एवम् अनुशास्यात्मजान् स्वयम् अनुशिष्टान् अपि लोकानुशासनार्थं महानुभावः परमसुहृद् भगवान् ऋषभापदेश उपशमशीलानाम् उपरतकर्मणाम् महामुनीनां भक्तिज्ञानवैराग्यलक्षणम् पारमहंस्य धर्मम् उपशिक्षमाणस्वतनयशतज्येष्ठम् परमभागवतं भगवज्जनपरायणं भरतं धरणिपालनायाभिषिच्य स्वयं भवन एवोर्वरितशरीरमात्र परिग्रह उन्मत्त इव गगनपरिदान प्रकीर्णकेश आत्मन् यारोपिता हवनीयो ब्रह्मावर्तात् प्रवव्राज जडान्तमूकबधिरपिशाचोन्मादकवद् अवधूतवेषो विभाष्यमाणोऽपि जनानां गृहीत मौनव्रतस्तूष्णीं बभूव तत्र तत्र पुरग्रामाकरकेटवाटकर्वटशिबिर व्रजघोषसार्तगिरिवनाश्रमादेश वनुपतम् अवनिचरापसदै परिभूयमानो मशिकाभिर्इव वनगजस्तर्जन ताडनावमेहनष्टीवन घ्रावश्रकृद्रजप्रक्षेपपूतिवातदुरुक्तैस्तद् अविगणयन्येवासत्संस्थान एतस्मिन् देहोपलक्षणे सत् अपदेश उभयानुभवस्वरूपेण स्वमहिमावस्थानेन समारोपिताहम् ममाभिमानत्वाद् अभिकण्डितमना पृथिवीम् एकचरपरिभ्राम अतिसुकुमारकरचरणोरस्थलविपुलबाह्वं सकल वदनाद्यवयवविन्यासप्रकृतिसुन्दरस्वभावहास सुमुखो नवनलिनदलायमानशिशिरतारारुणायत नयनरुचिरसदृशसुभगकपोलकर्णकण्ठनासो विगूढस्मितवदनमहोत्सवेन पुरवनितानां मनसि कुसुमशरासनम् उपददानपराग् अवलम्बमान कुटिलजटिलकपिशकेशभूरिबारो वधूतमलिननिजशरीरेण ग्रहगृहीत इवा दृश्यत यर्हि वा वस भगवान् लोकम् इमं योगस्याद्दा प्रतीपम् इवा चक्षाणस्तत्प्रतिक्रियाकर्मभीभत्सितम् इति व्रतम् आजगरम् आस्थितश्रयान एवाश्नाति पिबति खादत्यवमेहति हदति स्म चेष्टमान उच्चरित आदिग्दोद्देशः तस्य हयपुरीशसुरभि सौगन्ध्य वायुस्तं देशम् दशयोजनं समन्तात् सुरभिं चकार
एवं गो मृगकाकचर्यया व्रजं स्तिष्ठन् आसीन शयानकाकमृगगोचरित पिबति कादद्यवमेहति स्म इति नाना योगचर्याचरणो भगवान् कैवल्यपतिर् ऋषभो विरत परम महानन्दानुभव आत्मनि सर्वेषां भूतानाम् आत्मभूते भगवति वासुदेव आत्मनो व्यवधानानन्तरोदरभावेन सिद्धः समस्तार्थ परिपूर्णो योगैश्वर्याणि वैहायसमनो जपान्तर्दान परकाय प्रवेशदूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृपहृदयेनाभ्यनन्दत् हरि ओम तत्सत्।